श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 50 सर्गः। सह ताराङ्गदाभ्यान्तो सङ्गम्य हनुमान् कपिः विचिनोति स्म विन्ध्यस्य गुहाश्च गहनानि च। सिंहशार्दूलजुष्टाश्च गुहाश्च परितस्तदा विषमेषु नगेन्द्रस्य महाप्रस्रवणेषु च। आसेदुस्तस्य शैलस्य कोटिं दक्षिणपश्चिमां तेषां तत्रैव वसतां सकालो व्यत्यवर्तत। स हि देशो दुरन्वेष्यः गुहागहनवान् महान् तत्र वायुसुतः सर्वं विचिनोति स्म पर्वतम्। परस्परेण रहिताः अन्योन्यस्या विदूरतः गजो गवाक्षो गवयः शरभो गन्धमादनः मैन्दश्च द्विविधश्चैव हनुमान् जाम्बवानपि अंगदो युवराजश्च तारश्च वनगोचरः गिरिजालावृतान् देशान् मार्गित्वा दक्षिणां दिशं विचिन्वन्तस्ततस्तत्र ददृशुः विवृतं बिलं दुर्गं वृक्षबिलं नाम दानवेनाभिरक्षितम्। क्षुत्पिपासापरीतास्तु श्रान्तास्तु सलिलार्थिनः अवकीर्णं लतावृक्षैः ददृशुस्ते महाबिलम्। तत्र क्रौञ्चाश्च हंसाश्च सारसाश्चापि निष्क्रमन् जलार्द्राश्च क्रवाकाश्च रक्ताक्षाः पद्मरेणुभिः। ततस्तद्बिलमासाद्य सुगन्धिदुरतिक्रमम् विस्मयव्यग्रमनसः बभूवुर्वानरर्षभाः। सञ्जातपरिशङ्कास्ते तद्बिलं प्लवगोत्तमाः अभ्यपद्यन्त संहृष्टाः तेजोवन्तो महाबलाः। नानासत्त्वसमाकीर्णं दैत्येन्द्रनिलयोपमं दुर्दर्शमिव घोरञ्च दुर्विगाह्यञ्च सर्वशः। ततः पर्वतकूटाभः हनुमान् मारुतात्मजः अब्रवीद्वानरान् सर्वान् कान्तारवनकोविदः। गिरिजालावृतान् देशान् मार्गित्वा दक्षिणां दिशं वयं सर्वे परिश्रान्ताः न च पश्याम मैथिलीम्। अस्माच्चापि बिलाद्हंसाः क्रौञ्चाश्च सहसारसैः जलार्द्राश्च क्रवाकाश्च निष्पतन्ति स्म सर्वशः। नूनं सलिलवानत्र कूपो वा यदि वा ह्रदः तथा चेमे बिलद्वारे स्निग्धास्तिष्ठन्ति पादपाः। इत्युक्तास्तद्बिलं सर्वे विविशुः तिमिरावृतं
अचन्द्रसूर्यं हरयः ददृशूरो महर्षणम् निशाम्य तस्मात् सिंहांश्च तांस्तांश्च मृगपक्षिणः प्रविष्टा हरिशार्दूलाः बिलं तिमिरसंवृतम् न तेषां सज्जते दृष्टिः न तेजो न पराक्रमः वायोरिव गतिस्तेषां दृष्टिः तमसि वर्तते ते प्रविष्टास्तु वेगेन तद्बिलं कपिकुञ्जराः प्रकाशं चाभिरामं च ददृशुः देशमुत्तमम् ततस्तस्मिन् बिले भीमे नानापादपसङ्कुले अन्योन्यं सम्परिष्वज्य जग्मुर्योजनमन्तरम् ते नष्टसंज्ञाः तृषिताः सम्भ्रान्ताः सलिलार्थिनः परिपेतुर्बिले तस्मिन् कञ्चित्कालमतन्द्रिताः ते कृशादीनवदनाः परिश्रान्ताः प्लवङ्गमाः आलोकं ददृशुर्वीराः निराशाजीविते यदा ततस्तं देशमागम्य सौम्यावितिमिरं वनं ददृशुः काञ्चनान् वृक्षान् दीप्तवैश्वानरप्रभान् सालांस्तालांस्तमालांश्च पुन्नागान् वञ्जुलान् धवान् चम्पकान्नागवृक्षांश्च कर्णिकारांश्च पुष्पितान् स्तबकैः काञ्चनैश्चित्रैः रक्तैः किसलयैस्तथा आपीडैश्च लताभिश्च हेमाभरणभूषितान् तरुणादित्यसङ्काशान् वैदूर्यमयवेदिकान् विभ्राजमानान् वपुषा पादपांश्च हिरण्मयान् नीलवैदूर्यवर्णाश्च पद्मिनीः पतगैर्वृताः महद्भिः काञ्चनैः पद्मैः वृता बालार्कसन्निभैः जातरूपमयैर्मत्स्यैः महद्भिश्चाधपङ्कजैः नलिनीस्तत्र ददृशुः प्रसन्नसलिलायुताः काञ्चनानि विमानानि राजतानि तथैव च तपनीयगवाक्षाणि मुक्ताजालावृतानि च हैमराजतभौमानि वैदूर्यमणिमन्ति च ददृशुः तत्र हरयः गृहमुख्यानि सर्वशः पुष्पितान् फलिनो वृक्षान् प्रवाळमणिसन्निभान् काञ्चनभ्रमरांश्चैव मधूनि च समन्ततः मणिकाञ्चनचित्राणि शयनान्यासनानि च विविधानि विशालानि ददृशुस्ते समन्ततः हैमराजतकांस्यानां भाजनानां च सञ्चयान् अगुरूणां च दिव्यानां चन्दनानां च सञ्चयान् शुचीन्यभ्यवहार्याणि मूलानि च फलानि च
महार्हाणि च पानानि मधूनि रसवन्ति च दिव्यानामम्बराणां च महार्हाणां च सञ्चयान् कम्बलानां च चित्राणाम् अजिनानां च सञ्चयान् तत्र तत्र च विन्यस्तान् दीप्तान् वैश्वानरप्रभान् ददृशुः वानराः शुभ्रान् जातरूपस्य सञ्चयान् तत्र तत्र विचिन्वन्तः बिले तत्र महाप्रभाः ददृशुर्वानराः शूराः स्त्रियं काञ्चिददूरतः ताञ्च ते ददृशुस्तत्र चीरकृष्णाजिनाम्बरां तापसीं नियताहारां ज्वलन्तीमिव तेजसा विस्मिता हरयस्तत्र व्यवतिष्ठन्त सर्वशः पप्रच्छ हनुमांस्तत्र कासि त्वं कस्य वा बिलम् ततो हनुमान् गिरिसन्निकाशः कृताञ्जलिस्तामभिवाद्य वृद्धां पप्रच्छ का त्वं भवनं बिलं च रत्नानि चेमानि वदस्व कस्य इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 50 सर्गः।